గోల్డ్, ట్రస్టెడ్ గోల్డ్ బయర్స్. మీరు తాకట్టు పెట్టిన బంగారాన్ని విడిపించి ఈ రోజు ఉన్న మార్కెట్ ధరకు కొనబడను. कामाक्षि देव्यम्ब तवार्धदृष्ट्या मूकः स्वयं मूककवीर्यदासीत् तथा कुरु त्वं परमेश जाये त्वत्पादमूले प्रणतं दयार्द्रे। उत्तिष्ठोत्तिष्ठ वरदे उत्तिष्ठ जगदीश्वरी उत्तिष्ठ जगदाधारे त्रैलोक्यं मङ्गलं कुरु। शृणोषि कच्चिद्ध्वनिरुत्थितोऽयं मृदङ्गभेरी पटहानकानां वेदध्वनिं शिक्षितभूसुराणां शृणोषि भद्रे कुरु सुप्रभातम्। शृणोषि भद्रे ननु शङ्खघोषं वैतालिकानां मधुरं च गानम्। शृणोषि मातः पितकुक्कुटानां ध्वनिं प्रभाते कुरु सुप्रभातम्। मातर्निरीक्ष्य वदनं भगवान् शशाङ्को लज्जान्वितः स्वयमहो निलयं प्रविष्टः। द्रष्टुं त्वदीयवदनं भगवान् दिनेशो यायाति देवि सदनं कुरु सुप्रभातम्। पश्याम्ब केचिद्धृतपूर्णकुम्भाः केचिद्दयार्द्रे धृतपुष्पमालाः काचित् शुभाङ्ग्यो ननु वाद्यहस्ताः तिष्ठन्ति तेषां कुरु सुप्रभातम्। भेरी मृदङ्गपणवानकवाद्यहस्ताः स्तोतुं महेशदयिते स्तुतिपाठकास्त्वां तिष्ठन्ति देवि समयं तव काङ्क्षमाणाः। उत्तिष्ठ दिव्यशयनात् कुरु सुप्रभातम्। मातर्निरीक्ष्य वदनं भगवान् त्वदीयं नैवोत्थितः शशिधिया शयितस्तवाङ्के सम्बोधयाशु गिरिजे विमलं प्रभातम्। जातं महेशदयिते कुरु सुप्रभातम्। अन्तश्चरन्यास्तव भूषणानां झल् झल् ध्वनिं नूपुरकङ्कणानां श्रुत्वा प्रभाते तव दर्शनार्थी द्वारे स्थितोऽहं कुरु सुप्रभातम्। वाणी पुस्तकमम्बिके गिरिसुते पद्मानि पद्मासना रम्भा त्वं वरडम्बरं गिरिसुता गङ्गा च गङ्गाजलम्। काली ताळयुगं मृदङ्गयुगलं वृन्दाचलं तथा नीला निर्मलदर्पणधृतवती तासां प्रभातं शुभम्। उत्थाय। देवि शयनाद् भगवान् पुरारिः। स्नातुं प्रयाति गिरिजे सुरलोकनद्याम्। नौको हि गन्तुमनघे रमते दयार्द्रे। उत्तिष्ठ देवि शयनात् कुरु सुप्रभातम्। पश्याम्ब केचित् फलपुष्पहस्ताः केचित् पुराणि पठन्ति मातः। पठन्ति वेदान् बहवस्तवारे तेषां जनानां कुरु सुप्रभातम्। लावण्यशेवधिमवेक्ष्य चिरं त्वदीयम् कन्दर्पदर्पदळनोऽपि वशं गतस्ते। कामारिचुम्बितकपोलयुगं त्वदीयं द्रष्टुं स्थिता वयमये कुरु सुप्रभातम्। गाङ्गेयतोऽयमम बाह्यमुनीश्वरास्त्वां गङ्गाजलैः स्नयितुं बहवो घटांश्च। धृत्वा शिरस्सु भवतीमभिकाङ्क्षमाणाः द्वारे स्थिता हि वरदे कुरु सुप्रभातम्। मन्दारकुन्दकुसुमैरपि जातिपुष्पैः मालाकृता विरचितानि मनोहराणि। माल्यानि दिव्यपदयोरपि दातुमम्ब तिष्ठन्ति देवि मुनयः कुरु सुप्रभातम्। काञ्चीकलापपरिरम्भनितम्बबिम्बां काश्मीरचन्दनविलेपितकण्ठदेशम् कामेशचुम्बितकपोलमुदारनासां द्रष्टुं स्थिता वयमये कुरु सुप्रभातम्। मन्दस्मितं विमलचारु विशालनेत्रं कण्ठस्थलं कमलकोमलगर्भगौरम् चक्राङ्कितं च युगलं पदयोर्मृगाक्षी द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम्। मन्दस्मितं त्रिपुरनाशकरं पुरारेः कामेश्वरप्रणयकोपहरं स्थितं ते। मन्दस्मितं विपुलहासमवेक्षितुं ते मातस्थिताः वयमये कुरु सुप्रभातम्। माता शिशूनां परिरक्षणार्थं न चैव निद्रावशमेति लोके। माता त्रयाणां जगतां गतिस्त्वं सदा विनिद्रा कुरु सुप्रभातम्। मातर्मुरारि कमलासनवन्दिताङ्ग्याः हृद्यानि दिव्यमधुराणि मनोहराणि श्रोतुं तवाम्ब वचनानि शुभप्रदानि द्वारि स्थिता वयमये कुरु सुप्रभातम्। दिगम्बरो ब्रह्मकपालपाणिः विकीर्णकेशः फणिवेष्टिताङ्गः तथापि मातस्तव देवि सङ्गात् महेश्वरो भूत् कुरु सुप्रभातम्। अयि तु जननी दत्तस्तन्यपानेन देवी द्रविणशिशुरभूद्वैज्ञानसम्पन्नमूर्तिः। द्रविणतनयभुक्तक्षीरशेषं भवानी वितरसि यदि मातः सुप्रभातं भवेन्मे। जननि तव कुमारः स्तन्यपानप्रभावात् शिशुरपि तव भर्तुः कर्णमूले भवानी। प्रणवपदविशेषं बोधयामास देवी यदि मयि च कृपा ते सुप्रभातं भवेन्मे। त्वं विश्वनाथस्य विशालनेत्रा हालस्य नाथस्य नु मीननेत्रा एकाम्रनाथस्य नु कामनेत्रा कामेश जाये कुरु सुप्रभातम्। श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये त्वत्पादभक्तिं। भक्तिभरितः फलपुष्पपाणिः। एकाम्रनाथदयिते तव दर्शनार्थी तिष्ठत्ययं यतिवरो मम सुप्रभातम्। एकाम्रनाथदयिते ननु कामपीठे सम्पूजितासि वरदे गुरुशङ्करेण। श्रीशङ्करादिगुरुवर्य समर्चिताङ्घ्रिं द्रष्टुं स्थिता वयमये कुरु सुप्रभातम्। दुरितशमनदक्षौ मृत्युसन्तासदक्षौ चरणमुपगतानां मुक्तिदौ ज्ञानदौ तौ। अभयवरदहस्तौ द्रष्टुमम्बस्थितोऽहं त्रिपुरदळनजाये सुप्रभातं ममार्ये। मातस्तदीयचरणं हरिपद्मजाद्यौः वन्द्यं रथाङ्गसरसीरुहशङ्खचिह्नम्। द्रष्टुं च योगिजनमानसराजहंसं द्वारि स्थितोऽस्मि वरदे कुरु सुप्रभातम्। पश्यन्तु केचिद्वदनं त्वदीयं स्तुवन्तु कल्याणगुणांस्तवान्ये। नमन्तु पादाब्जयुगं त्वदीयाः द्वारि स्थितानां कुरु सुप्रभातम्। केचित् सुमेरोः शिखरेति तुङ्गे केचिन्मणिद्वीपवरे विशाले। पश्यन्तु केचित्त्वमृताब्धिमध्ये पश्याम्यहं त्वामिह सुप्रभातम्। शम्भोर्वामाङ्कसंस्थां शशिनिभवदनां नीलपद्मायताक्षी श्यामाङ्गां चारुहासां निबिडतरुकुचां पक्वबिम्बाधरोष्टी। कामाक्षी कामदात्रीं कुटिलकचभरां भूषणैर्भूषिताङ्गी पश्यामः सुप्रभाते प्रणतजनिमतामद्य नः सुप्रभातम्। कामप्रदा कल्पतरुर्विभासि नान्यागतिर्मे ननु चातकोऽहम्। वर्षस्य मोघः कनकाम्बुधाराः काश्चिदुधाराः मयि कल्पयाशु। त्रिलोचनप्रियां वन्दे वन्दे त्रिपुरसुन्दरी त्रिलोकनायिकां वन्दे सुप्रभातं ममाम्बिके। त्रिलोचनप्रियां वन्दे वन्दे त्रिपुरसुन्दरी त्रिलोकनायिकां वन्दे सुप्रभातं ममाम्बिके। कामाक्षि देव्यं तवार्धदृष्ट्या कृतं मयेदं खलु सुप्रभातम्। सद्यः फलं मे सुखमम्बलब्धं तथा च मे दुःखदशा गता हि। ये वा प्रभाते पुरस्तवार्ये पठन्ति भक्त्या ननु सुप्रभातम्। शृण्वन्ति ये वा त्वयि बद्धचित्ता तेषां प्रभातं कुरु सुप्रभातम्। तेषां प्रभातं कुरु सुप्रभातं कुरु सुप्रभातम्।